ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகாபெரிவா சரணம். நமஸ்காரம். நாராயணியம்லைப்பை 86வது தசகத்திலேருந்து படிக்கலான் இருக்கேன். ஓம் ஸ்ரீ ஹரையே நமஹ. சால்வோ பைஷ்மி விவாஹே யதுபல விஜிதஹ சந்திரச்சூடாத் விமானம் விந்தன் சௌபம் சமாயி त्वयि वसति कुरुन् त्वत्पुरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्धन् निखिलयतु भटैः न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तम् तावत् त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यो शौभेशं तं न्यरुन्दाः स च किल गदया शाङ्गमभ्रंशयत्ते मायातातं व्यहिंसीत् अपि तव पुरतः तत्त्वयापीक्षणार्थं नान्यायीत्याहुरेके ददिदमवत्मतं व्यास एवन्यषेधीत् क्षिप्त्वा सौभं गदा चूर्णितमुदकनिधौ मंशु साल्वेऽपि चक्रे नोत्कृते दन्तवक्त्रः प्रसभमभिपतन्नभ्यमुञ्चत् गदां ते कौमोदक्या हतोऽसा अपि सुकृतनिधिः चैत्यवत् प्रापदैक्यो सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षनाथोऽवतारः त्वया यातेऽथ जाते किल कुरु सदसि द्यूतके संयतायाः ग्रन्थन्यायान्यसेन्याः सकरुणमकृताः चेलमालामनन्ताम् अण्णान्तप्राप्तशर्वां सजमुनिचकित द्रौपदी चिन्तितोक्त प्राप्तशाकान्नमश्नन् मुनिगणमकृताः तृप्तिमन्तं वनान्ते युद्धोद्योगे तमन्त्रे मिलति सति वृतः फल्गुनेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्तौ भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेन व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं शोभयित्वा कतो भूः जिष्णो स्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालु खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्यये कोऽयमात्मा को वध्य कोऽत्र हन्ता तदिह वधभियं प्रोज्यमय्य पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपं भक्तो तं सेत भीष्मे तव धरणिभर क्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत् अयुतसमधिकं प्राप्तसादे च पाते निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदादपागाः
युद्धे द्रोणस्य हस्ती स्थिररनभगतत्तेरितं वैष्णवास्त्रं वक्षस्याधत्तचक्रः तगितरविमहाः प्रार्थयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृतमौलिं तत्रापि पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत् युद्धादौ तीतगामी सकलु हलधरो नैमिषक्षेत्रमृच्छन् अप्रत्युत्तायिसूत क्षयकृदथ सुतं तत्पदे कल्पयित्वा यज्ञघ्नं पल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमशमं वीक्षयातः पुरीं ते संसुप्तद्रौपदेय क्षभनहतधियं द्रौणीमेत्यत्वदुक्त्या तन्मुक्तं भ्राममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्छित्यै पाण्डवाना पुनरपि च विशत् युत्तरा गर्भमस्त्रे रक्षण्यङ्गुष्ठमात्रः किल जठरमकाः चक्रपाणिर्विभो त्वं धर्मौघं धर्मसूनोः अभिदत्तदखिलं चन्द्रमृत्युः स भीष्मः त्वां पश्यन् भक्तिपूर्णै वहि सपदि ययो निष्कल ब्रह्मभूयौ संयाज्याताश्वमेधैः त्रिभिरतिमहितैः धर्मजो पूर्णकामो सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। ओम श्री हरये नमः। दशकं 87. कुचेलनामा भवतः सतीत्यता गतः स शान्तिपणिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदुचे पथवृत्तिलब्धये रमापति किं न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधातया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकाद्ययौ महन्पटान्ते मृदुकानुपायनौ गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु चैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च विजितं करे गृहीत्वा कथय पुरा कृतं यदिन्थनातं गुरुदारचोदितैः अपतु वर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् मृदुकं बलादथ प्रगृह्य मुष्टौ सकृताशिते त्वया कृतं नन्वियतेदि सम्प्रमाद् रमाखिलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशा महासुखं पदापरे द्युर्द्रविणं विना ययौ विचित्ररूपस्तव गल्वनुग्रहः यदि हया शिष्यमदास्यतच्युतो
वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधी पुनः त्रमाद पश्यन्मनिति प्रमालयम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध च त्वत्करुणामहाद्भुतां सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान् ओं श्रीहरये नमः. दशकं 88. प्रागे आचार्यपुत्रा हृतिनिशमनया स्वीयषट्सूनुवीक्षा काङ्क्षन्त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्वं धातुच्छाबाद्हिरण्यान्वितकशिपु भवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथाः पूर्वपुत्रान् मरीषेः श्रुतदेव इति श्रुतं द्विजेन्द्रौ बहुलाश्वं नृपतिं च भक्तिपूर्णौ युगपत्वमनुग्रहीतु कामः मिथिलां प्रापिततापसैः समेतः गच्छन् द्विमूर्तिरुभयोर्युगपण्डिकेतौ एकेन भूरि विहितोपचारः अन्येन दत्तिनभृदैः चपलौ दनाद्यैः तुल्यं प्रसेदित दत्तात् च मुक्तिमाभ्याम् भूयो दत्त्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतु त्वयि मनुजधिया कुण्ठिता चास्य बुद्धिं तत्त्वारूढां विधातु परमतमपदप्रेक्षणेनेति मल्ये नष्टास्तास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसरे द्वारका मापपातः मैत्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्यप्ररोदौ श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशाणु माणिस त्वामपृष्ट्वा द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानसूतिगेहौ पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं ततान्याः सुरवरनगरीः विद्यया साध्य सद्योः मोगोद्योगः पतिष्यन् हुतभुजि भवता सस्मितो वारितोऽभूत् साधं तेन प्रतीचीं दिशमतिजविना स्यन्दनेनाभियातो लोकालोकं व्यतीतः तिमिरभरमथो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं
स्थितमतविजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदं ते तत्रासीनौ भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गौ मूर्तीनामीशितारौ परमिहतिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो निमित्तक्षेमरूपम् युवा मामेव द्वा अधिकविवृतान्तर्हिततया विभिन्नौ संद्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायादाः प्रणुतमहिमा पाण्डुजनुषाम् एवं नानाविहारैः जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यन्यभेदैः अतुलविहृतिभिः प्रीणयन्नेन नेत्राः भूभारक्षेपदम्भात् पदकमलजुषां मोक्षनायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषुमनुजता रूषितस्त्वं व्यलासीः प्रायेण द्वारवत्यामवृतदयितदा नारदस्वद्रसाद्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता त्वत्त्वबोधौ भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्वत्तयेव प्राप्तो विज्ञानसारं स किल जनहिता याधुनास्ते बदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिरतुलैः आश्रमैर्योगभेदैः आतिं तीत्वा समस्ताममृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वातिशान्त्यै पवनपुरपते भक्तिपूर्त्यै च भूयाः ओम श्री हरये नमः दशकं 89 रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्य सम्पद्यः तदिह मदकृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवदीयेच्युतिकथाम् सद्यप्रसादरुषितान् विधिशङ्करादि केचिद्विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं वृकासुर उदाहरणं किलास्मिन् शकुनिजस्य तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरं स च दिदेश गिरीशमुपासितुं न तु भवन्तमभन्तुमसाधुषु तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरच्छित्वा सत्यः
पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करदानेन निधनो जगन्नाथाद्वौरे भवति विमुखाणां क्वशुभदीः मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोतरुद्रं दैत्याद्भीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदम् अधिरोक्ष्यं तमुद्वीक्ष्य सर्वं दूरादेवाकृतस्पौ पटुवटु वपुषा तस्तिषे दानवाय भद्रं ते शाकुनेय भ्रंसि किमधुना त्वं पिशाचस्य वाचा सन्देहच्छेन्मदुक्तौ तव किमु न करोषि अङ्गुलीमङ्गमौलौ इत्थं तद्वाक्यमूढः शिरसि कृतकरः सोपतच्छिन्नपातौ भ्रंशोऽह्येवं परोपासितुरपि शगतिः शूलिनोऽपि त्वमेव भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन् नदिघसत्पथां वेदितुम् अयं पुनरनातरारुदितरुद्धरोषे विधौ हरेऽपि च जिहिंसिषौ गिरिजयाधृते त्वामगात् सुप्तं रमाङ्गभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादसिंहमिह भूषणमित्यवादीः निश्चित्यते चत्सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेव अच्युत पुनश्च्युतिदोषहीनं सत्वोच्चैकतनुमेव वयं भजामः जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिवः स्तुतं विष्णो सच्चित् परमरसनिद्वैतवपुषौ परात्मानौ भूमन् पशुपवनिता भाग्यनिवहौ परितापश्रान्ते पवनपुरवासिन् परिभजे ஓம் ஸ்ரீ ஹரையே நமஹ. இப்போ 86வது தசகத்திலேருந்து 89வது தசகம் வரைக்கும் படிச்சிருக்கேன். ஓம் ஸ்ரீ குருவாயூரப்பா சரணம். ராதே கிருஷ்ணா. ஓம் ஸ்ரீ மகாபெரிவா சரணம். நமஸ்காரம்.